जय श्री कृष्ण। प्रणाम। संज्ञा प्रकरण का पाठ। वृद्धिरादैच वृद्धिरादैच अदें गुणः अदें गुणः इको गुण वृद्धि इको गुण वृद्धि न धातु लोप आर्ध धातु के न धातु लोप आर्थ धातु के ङीति च ङीति च दीधि वेवीटां दीधि वेवीटां हलोनन्तराः संयोगः हलोनन्तराः संयोगः मुखनासिका वचनोनुनासिकः मुखनासिका वचनोनुनासिकः तुल्यस्य प्रयत्नं सवर्णं तुल्यस्य प्रयत्नं सवर्णं दाधाघ्वदाप् दाधाघ्वदाप् इग्गणः सम्प्रसारणम् इग्गणः सम्प्रसारणम् आद्यन्तौटकितो आद्यन्तौटकितो मिदचोन्त्यात् परः मिदचोन्त्यात् परः ए च इघ्रस्वादेशे ए च इघ्रस्वादेशे षष्ठीस्थाने योगा षष्ठीस्थाने योगा स्थानेन्तरतमः स्थानेन्तरतमः उरण रपरः उरन् रपरः अलोन्त्यस्य अलोन्त्यस्य ङिच्च ङिच्च आदेः परस्य आदेः परस्य अनेकाल्शित् सर्वस्य अनेकाल्शित् सर्वस्य अदर्शनं लोपः अदर्शनं लोपः प्रत्ययस्य लुक्श्लुलुपः प्रत्ययस्य लुक्श्लुलुपः अचोन्त्यादिटि अचोन्त्यादिटि अलोन्त्यात् पूर्व उपधा अलोन्त्यात् पूर्व उपधा तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य तस्मादित्युत्तरस्य अणुदित् सवर्णस्य च प्रत्ययः अणुदित् सवर्णस्य च प्रत्ययः तपरस्तत्कालस्य तपरस्तत्कालस्य आदिरन्त्येन सहेता आदिरन्त्येन सहेता सार्वधातुकमपित् सार्वधातुकमपि ऊकालोज्झ्रस्वदीर्घप्लुतः ऊकालोज्झ्रस्वदीर्घप्लुतः उच्चैरुदात्तः उच्चैरुदात्तः नीचैरनुदात्तः नीचैरनुदात्तः समाहारः स्वरितः समाहारः स्वरितः अपृक्त एकाल् प्रत्ययः अपृक्त एकाल प्रत्ययः अर्थवदधातुरप्रत्ययः प्रातिपदिकम् अर्थवदधातुरप्रत्ययः प्रातिपदिकम् कृत्तद्धितसमासाश्च कृत्तद्धितसमासाश्च यथा संख्यमनुदेशः समानाम् यथा संख्यमनुदेशः समानाम् अनुदात्तङ्गित आत्मनेपदम् अनुदात्तङ्गित आत्मनेपदम् स्वरितं यतः कर्तृभिप्राये क्रियाफले स्वरितं यतः कर्तृभिप्राये क्रियाफले शेषात् कर्तरि परस्मैपदम् शेषात् कर्तरि परस्मैपदम् ह्रस्वं लघु ह्रस्वं लघु संयोगे गुरु संयोगे गुरु दीर्घञ्च दीर्घञ्च यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेऽङ्गम् यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेऽङ्गम् सुप्तिङन्तं पदम् सुप्तिङन्तं पदम् बहुषु बहुवचनम् बहुषु बहुवचनम् द्वेकयोर्द्विवचनैकवचने द्वेकयोर्द्विवचनैकवचने लः परस्मैपदम् लः परस्मैपदम् तङानावात्मनेपदम् तङानावात्मनेपदम् तिङस्त्रीणि त्रीणि प्रथममध्यमोत्तमाः तिङस्त्रीणि त्रीणि प्रथममध्यमोत्तमाः तान्येकवचन बहुवचनान्येकशः तान्येकवचन द्विवचन बहुवचनान्येकशः सुपः सुपः विभक्तिश्च विभक्तिश्च
युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः अस्मद्युत्तमः अस्मद्युत्तमः शेषे प्रथमः शेषे प्रथमः परः सन्निकर्षः संहिता परः सन्निकर्षः संहिता विरामोऽवसानं विरामोऽवसानं प्रातिपदिकार्थ लिङ्गपरिमाण वचनमात्रे प्रथमा प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा सम्बोधने च सम्बोधने च सामन्त्रितं सामन्त्रितं सम्बुद्धिः सम्बुद्धिः प्रत्ययः प्रत्ययः परश्च परश्च आद्युदात्तश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ अनुदात्तो सुप्पितो सनाद्यन्ताः धातवः सनाद्यन्ताः धातवः